महाभारतं सौगन्धिकापुष्पहरणम्। हनुमान् कदलीवने शयानः आसीत्। तस्य मुखं रक्तवर्णीयं, नेत्रद्वयं हरितवर्णीयं च दृश्यते स्म। सुवर्णवर्णीयं शरीरं, बृहत् भ्रूद्वयं च आसीत् तस्य। मार्गे शयानं तादृशं हनुमन्तं दृष्टवतः भीमस्य किञ्चित् अपि भयं न अभवत्। सः हनुमतः समीपम् आगत्य सिंहनादं कृतवान्। हनुमान् नेत्रे उद्घाट्य भीमं दृष्ट्वा, वत्स, अहं वृद्धः अस्मि, मम ज्वरः अपि अस्ति। श्रान्तं निद्रां कुर्वन्तं मां किमर्थं भवान् उत्थापितवान्? मादृशं वानरं मानवः भवान् किमर्थं पीडयति? ज्येष्ठेभ्यः कथं गौरवं दातव्यम् इति भवता न ज्ञातं वा? भवान् किमर्थम् एकाकी सन् एवम् अटन् अस्ति? इतोपि अग्रे स्थिते मार्गे देवताः सञ्चरन्ति, तत्र मानवैः न गन्तव्यम्। मम वचनं श्रुत्वा भवान् प्रतिगच्छतु इति उक्तवान्। अहं भीमनामकः क्षत्रियः। कुरुवंशे मम जन्म जातम्। भवान् कः? भवान् किमर्थं वानररूपं धृतवान् अस्ति? मार्गं त्यजतु तावत् इति उक्तवान् भीमः। तदा हनुमान् उक्तवान्, अहं वानरः अस्मि, मार्गं न त्यजामि। मया सह कलहं विना प्रतिगमनं क्षेमकरम् इति। भवान् मार्गं न त्यजति चेत् भवता सह अहं कलहं कृत्वा मार्गं कल्पयित्वा अग्रे गमिष्यामि इति उक्तवान् भीमः। वत्स, अहं वृद्धः अस्मि, रुग्णः अपि अस्मि, अतः इतस्ततः चलितुं न शक्नोमि अहम्। यदि गन्तव्यम् एव इति अस्ति तर्हि भवान् माम् अतिक्रम्य गच्छतु नाम इति भीमम् उक्तवान् हनुमान्। तदा भीमः, तथा अतिक्रम्य गमनं दोषाय भवति, अन्यथा यथा हनुमान् समुद्रम् उल्लङ्घ्य गतवान् तथा अहम् अपि गच्छेयम् इति उक्तवान्। सः हनुमान् कः? सः किमर्थं समुद्रम् उल्लङ्घ्य गतवान् इति कृत्रिमकुतूहलेन पृष्टवान् हनुमान्। अहम् इव हनुमान् अपि वायुपुत्रः, सः अत्यन्तं वीरः, चिरब्रह्मचारी च। हनुमान् दुष्टशिक्षकः, शिष्टरक्षकः चापि। श्रीरामलक्ष्मणयोः प्रियः सेवकः सः। श्रीरामसीतालक्ष्मणानां वनवाससमये अहर्निशं तैः सह स्थितवान् आसीत् सः। धीरः सः मम अग्रजः। रामस्य पत्नीं यदा रावणः नीत्वा लङ्कायां स्थापितवान् तदा हनुमान् तस्याः अन्वेषणार्थं समुद्रम् उल्लङ्घ्य लङ्कां गतवान्। अहम् अपि हनुमान् इव शक्तिमान् अस्मि। भवान् मार्गं त्यजतु, अन्यथा अग्रे भवता कष्टम् अनुभोक्तव्यं भवेत् इति उक्तवान् भीमः। हनुमान् भीमस्य अहङ्कारं दृष्ट्वा हसन्, वत्स, भवान् मां किमर्थं पीडयति? अहं मार्गपार्श्वे अस्मि, मम पुच्छमात्रं मार्गे अस्ति। माम् अतिक्रम्य गन्तुम् इच्छा नास्ति चेत् मम पुच्छं पार्श्वे अपसार्य गच्छतु नाम भवान् इति उक्तवान्। भीमः औदासीन्येन हनुमतः पुच्छं वामहस्तेन उन्नेतुं प्रयत्नं कृतवान्, परन्तु पुच्छस्य किञ्चिदपि चलनं न अभवत्। भीमः आश्चर्यचकितः। सः हस्तद्वयेन स्वपूर्णशक्त्या पुच्छम् उन्नेतुं प्रयत्नं कृतवान्, तथापि साफल्यं न प्राप्तम्। एतस्मात् भीमः नितरां लज्जितः। सः हनुमन्तं नमस्कुर्वन्, स्वामिन्, अहङ्कारिणं मां क्षाम्यतु। भवान् सामान्यः न, गन्धर्वः वा
सन्यासी वा स्यात्। कृपया भवान् स्वकथां श्रावयतु, मां स्वस्य शिष्यं भावयतु इति उक्तवान्। तदा हनुमान्, भीम, अहम् एव हनुमान्। वालिसुग्रीवयोः यदा वैरत्वं जातं, तदा सुग्रीवः स्वसहायार्थं मम सख्यं सम्पादितवान् इति वदन् रामायणकथां श्रावितवान्। अनन्तरं हनुमान्, अहम् अत्रैव वसामि, अत्र गन्धर्वाः विद्याधराः च प्रतिदिनं रामकथां पद्यरूपेण गायन्तः भवन्ति। तत् शृण्वन् अहं सन्तोषेण समयं यापयन् अस्मि। अत्र मानवाः न सञ्चरन्ति। भवान् किमर्थम् अत्र आगतवान् इति पृष्टवान्। भीमः हनुमन्तं साष्टाङ्गं नमस्कृत्य, स्वामिन्, भवतः दर्शनेन अद्य मम जीवनं सार्थकं जातम्। समुद्रोल्लङ्घनसमये भवतः यत् रूपम् आसीत् तत् अहं द्रष्टुम् इच्छामि इति उक्तवान्। तदानीनन्तररूपम् अद्य दर्शयितुं शक्यते वा? कालानुगुणं सर्वस्य परिवर्तनं भवति एव खलु इति उक्तवान् हनुमान्। तथापि भीमः अनुरोधपूर्वकं प्रार्थितवान् यत् तत् रूपं दर्शनीयम् एव इति। तदा हनुमता स्वशरीरं भयङ्करं वर्धितम्। तस्य शरीरं कदलीवनम् आक्रम्य आकाशं स्पृशति स्म इव। सः सूर्यः इव प्रकाशते स्म। तदीये नेत्रे अपि अग्निः इव प्रज्वलतः स्म। दन्ताः दीर्घाः क्रूराः च दृश्यन्ते स्म। पुच्छं दीर्घं सत् भूमिं स्पृशति स्म। तदा हनुमान् भीमम् उक्तवान्, वत्स, मम रूपं दृष्टवान् खलु? भवान् इच्छति चेत् इतोपि मम रूपं वर्धयिष्यामि। शत्रूणां पुरतः इतोपि भयङ्करः भवेयम्। भवान् तत् रूपं द्रष्टुं न शक्नुयात् इति। भीमः, महात्मन्, भवतः एतत् रूपम् एव द्रष्टुं न शक्यते मया। मम दृष्टिः पराहता अस्ति। भवतः एतत् रूपम् उपसंहरतु कृपया इति उक्तवान्। तदा हनुमान् स्वसामान्यरूपं धृत्वा भीमम् आलिङ्ग्य, वत्स, भवान् एतेन मार्गेण गच्छति चेत् सौगन्धिकावनं प्राप्नोति। भवतः शुभं भवतु। यदा कष्टम् आपतति तदा मां स्मरतु। भवान् साहसेन सौगन्धिपुष्पं यदि अवचिनुयात् तर्हि देवताभिः सह कलहः करणीयः भवेत् इति उक्त्वा अदृश्यतां गतः। द्विगुणितेन उत्साहेन भीमः अग्रे गत्वा पर्वतयोः मध्ये प्रहरन्त्याः नद्याः तीरे सौगन्धिकावनं दृष्टवान्। तत्र विकसितानि सौगन्धिकापुष्पाणि सुगन्धयुक्तानि सुन्दराणि च आसन्। द्रौपद्याः इच्छां पूरयितुं भीमः तत् पुष्पम् अवचेतुं यावत् उद्युक्तः तावता भयङ्कराः राक्षसाः रक्षकाः च आयुधानि गृहीत्वा तत्र आगत्य भीमं गृहीतवन्तः। भवान् अत्र किमर्थम् आगतवान् इति पृष्टवन्तः च। अहं कुरुवंशीयः, पाण्डुराजस्य पुत्रः, धर्मराजस्य अनुजः च। एतानि सौगन्धिकापुष्पाणि स्वीकर्तुम् अहम् आगतवान् अस्मि इति उक्तवान् भीमः। एतत् कुबेरस्य वनम्। अत्र मानवैः न आगन्तव्यम्। कुबेरस्य अनुमतिं स्वीकृत्य यथेष्टं पुष्पाणि स्वीकरोतु तावत् इति उक्तवन्तः राक्षसाः। तदा भीमः, कुबेरः कुत्र अस्ति इति अहं न जानामि। तेषां पुष्पाणां निमित्तं मया अन्यः किमर्थं याचनीयः? अहं क्षत्रियः अस्मि। यत् इच्छामि तत् स्वशक्त्या एव सम्पादयामि। एतत् कुबेरस्य सरोवरं तु नास्ति। एतत् सर्वं भगवतः सृष्टिः। अत्र परस्परं याचनं किमर्थम् इति तान् उक्तवान्।
राक्षसानां विरोधम् अपि अविगणय्य भीमः सौगन्धिकापुष्पसरोवरम् अवतीर्णवान्। एतत् दृष्ट्वा राक्षसाः भीमेन सह युद्धं कर्तुम् उद्युक्ताः। भीमः गदया तेषाम् उपरि प्रहारं कृतवान्। केचन मृताः अपि। केचन ततः धावन्तः कुबेरस्य समीपं गतवन्तः। एतं विषयं तं सूचितवन्तः च। भीमः पुष्पाणि अवचिनोतु नाम अत्र मम विरोधः नास्ति, भवन्तः अपि मौनं तिष्ठन्तु इति राक्षसान् उक्तवान् कुबेरः। तदनन्तरं राक्षसाः प्रत्यागत्य यावत् दृष्टवन्तः तावता भीमः सौगन्धिकापुष्पाणि अवचिन्वन् आसीत्। एतावता धर्मराजः भीमस्य अनुपस्थितिं दृष्ट्वा द्रौपदी, भीमः कुत्र गतवान्? भवती तं कुत्रापि प्रेषितवती वा? इति तां पृष्टवान्। सौगन्धिकापुष्पनिमित्तम् ईशान्यदिशि भीमः गतवान् इति उक्तवती द्रौपदी। तदा घटोत्कचः स्वपरिवारेण सह तत्र आगत्य भीमः यत्र आसीत् तत्र पाण्डवान् प्रापितवान्। तदा भीमः द्रौपद्यै सौगन्धिकापुष्पं दत्तवान्। पाण्डवाः कुबेरस्य अनुमतिं स्वीकृत्य अर्जुनस्य प्रतीक्षां कुर्वन्तः गन्धमादनपर्वतस्य उपरि स्थितवन्तः। अनन्तरं घटोत्कचः तान् सर्वान् नारायणाश्रमसमीपं प्रापय्य तेषाम् अनुज्ञां प्राप्य परिवारेण सह स्वोद्दिष्टं स्थानं गतवान्। एवं सति एकदा जटासुरनामकः राक्षसः द्रौपद्याः अपहरणार्थं ब्राह्मणवेषं धृत्वा धर्मराजस्य समीपम् आगतवान्। अहं परशुरामस्य शिष्यः अस्मि। सकलशास्त्राणि अस्त्रविद्यां च अधीतवान् अस्मि अहम् इति उक्तवान् च। धर्मराजः जटासुरस्य वचने विश्वस्य आत्मना सह वासं कर्तुं तस्मै अनुमतिं दत्तवान्। एकदा भीमः मृगयार्थं गतवान् आसीत्। रोमशः, धौम्यः, अन्ये मुनयः च आश्रमतः अन्यत्र गतवन्तः आसन्। तस्मिन् समये जटासुरः पाण्डवानाम् आयुधानि चोरयित्वा त्रीन् पाण्डवान् द्रौपदीं च अपहृत्य धावितवान्। सहदेवः कथञ्चित् तस्य भुजात् अवतीर्य राक्षसेन चोरितेषु आयुधेषु एकं स्वीकृत्य भीमस्य नाम उच्चैः वदन् राक्षसम् अनुसृत्य धावितवान्। धर्मराजः, भोः दुष्टः भवान् किमर्थम् एव अधर्मकार्यं करोति? यदि भवती सामर्थ्यम् अस्ति तर्हि अस्माकम् आयुधानि प्रत्यर्प्य अस्माभिः सह युद्धं करोतु। अस्माकम् अपराधः कः? भवन्तं तु अतिथिः इव वयं दृष्टवन्तः इति राक्षसं धर्मोपदेशं कृतवान्। तच्छ्रुत्वा सहदेवः, भवान् किमर्थं वृथा एतम् उपदिशति? यदि शक्यते तर्हि सः मारणीयः, अन्यथा सः अस्मान् मारयेत्। अन्यः मार्गः एव नास्ति इति वदन् राक्षसस्य समीपम् आगतवान्। तावता भीमः कुतश्चित् तत्र आगतवान्। जटासुरः धर्मराजं, नकुलं, द्रौपदीं च अवतीर्य भीमेन सह युद्धार्थम् उद्युक्तः जातः। यावत् जटासुरः शक्तिहीनतां प्राप्नुयात् तावत् भीमः तेन सह बाहुयुद्धं कृत्वा अन्ते तम् उपरि उन्नीय भ्रामयित्वा अधः पातितवान्। तेन जटासुरः प्राणैः वियुक्तः अभवत्। अनन्तरं सर्वे आश्रमम् आगतवन्तः। गतवतः अर्जुनस्य 5 वर्षाणि अतीतानि आसन्। सः इतोपि न आगतः आसीत्। तस्य प्रतीक्षां कुर्वन्तः पाण्डवाः तस्मिन् प्रान्ते स्थितान् पर्वतान्, आश्रमान् च पश्यन्तः कालं यापितवन्तः। एकस्मिन् दिने 4 पाण्डवाः अपि एकत्र उपविश्य
सम्भाषणं कुर्वन्तः आसन्। तदा एकं प्रकाशमानं पुष्पकविमानम् आकाशमार्गेण पाण्डवानां समीपम् आगत्य पर्वतपार्श्वे स्थितम्। तस्मात् अर्जुनः देवतापुरुषः इव अवतीर्णवान्। स्वर्गात् आगतः अर्जुनः अग्रजौ नमस्कृत्य अग्रजौ आलिङ्ग्य तेषां पार्श्वे एव उपविष्टवान्। पाण्डवाः इन्द्रस्य रथम् आश्चर्येण दृष्टवन्तः। तस्य सारथिं मातलिं गौरवेण सत्कृतवन्तः च। स्वर्गस्थानं कुशलवार्तां पृष्टवन्तः। तेषां प्रश्नानाम् उत्तरं दत्त्वा मातलिः पुनः रथम् आरुह्य स्वर्गं प्रति प्रस्थितवान्। इन्द्रः अर्जुनाय अनेकानि दिव्यास्त्राणि आभरणानि च दत्तवान् आसीत्। सः तानि द्रौपद्यै दत्त्वा धर्मराजस्य पार्श्वे एव उपविश्य स्वर्गे प्रवृत्तान् अनुभवान् वक्तुम् उद्युक्तः। दितेः पुलोमा कालका नाम पुत्रद्वयम्। ते तपसा ब्रह्माणं तोषयित्वा वरं प्राप्तवत्यौ यत् देवदानवतः अस्मत्सन्ततेः मरणं न भवेत्, हिरण्यं नाम महत् नगरं वासस्थानं भवेत् इति। एतस्मात् कारणतः पुलोमा कालका च तस्मिन् नगरे वसन्त्यौ देवतानाम् अपेक्षां कुर्वत्यौ जीवतः स्म। अहं तत्र राक्षसान् जित्वा तत् नगरं प्रविष्टवान्। रथचालनं तत्र महत् कष्टकरम् आसीत्, यतः मार्गे राक्षसानां शवानि राशिरूपेण पतितानि आसन्। नगरे सर्वत्र स्त्रीणां रोदनस्वरः श्रूयते स्म। मम रथस्य शब्दं श्रुत्वा राक्षसस्त्रियः गृहस्य अन्तः निलीय उपविष्टवत्यः आसन्। एतस्मिन् नगरे पूर्वं देवताः वसन्ति स्म। इन्द्रः अपि तत्रैव आसीत्। ब्रह्मणः वरेण गर्वं प्राप्य राक्षसाः देवताः बहिः प्रेषयित्वा एतत् नगरं स्वायत्तीकृतवन्तः इति मातलिः माम् उक्तवान्। पुलोमाकालकयोः मारणं कथम् इति इन्द्रः ब्रह्माणं यदा पृष्टवान्, तदा ब्रह्मा देवदानवजातीयाः एव तत् कार्यं कर्तुं शक्नुवन्ति इति उक्तवान्। अतः इन्द्रः एतत् कार्यनिमित्तं मां नियोजितवान्। पुलोमाकालके मारयितुं मह्यं दिव्यास्त्राणि अपि दत्तवान् सः। अहं तैः दिव्यास्त्रैः पुलोमाकालके सुलभतया जित्वा तयोः नगरं प्रविष्टवान् इति। अनन्तरदिने सर्वे नित्यकर्माणि समापितवन्तः। धर्मराजः अर्जुनम् आहूय भवता आनीतानि दिव्यास्त्राणि दर्शयतु इति सूचितवान्। अर्जुनः स्नानादिकं समाप्य देवदत्तानामकं शङ्खम् अन्यानि दिव्यास्त्राणि च दर्शितवान्। तस्मिन् समये नारदः तत्र आगत्य अर्जुन, एतानि अस्त्राणि उचितकारणेन विना कदापि न उपयोक्तानि। तस्मात् अपायः अस्ति। युद्धे भवान् एतेषाम् उपयोगं यदा करिष्यति तदा अवश्यम् अहं तत्र उपस्थाय भवतः कौशलं द्रक्ष्यामि इति उक्त्वा ततः निर्गतवान्। अनुवर्तते